जय श्री राम, जय हनुमान जी महाराज। प्यारे भक्तों, आप सभी का हमारे सनातन मंत्र में स्वागत एवं अभिनंदन है। प्यारे भक्तों, आप सभी के सभी कष्ट पल भर में दूर हो जाएंगे। बस आप प्रभु की आराधना करना शुरू कर दीजिए। हमारे प्रभु हनुमान जी महाराज की जो भी आराधना करता है उसके जीवन से सभी संकट क्षण भर में दूर हो जाते हैं। तो प्यारे भक्तों, आइए बिना देर किए हनुमान महाप्रभु का एक दिव्य मंत्र सुनते हैं अथवा जाप करते हैं। लेकिन उससे पहले अगर आप चैनल पर नए हैं तो चैनल को सब्सक्राइब कर लीजिए और कमेंट बॉक्स में जाकर जय श्री राम, जय बालाजी सरकार लिखकर अपनी हाजिरी जरूर लगाएं। तो प्यारे भक्तों, आइए सुनते हैं महाप्रभु की महान चमत्कारी मंत्र। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धि बलं यशोधैर्यं निर्भत्म रोगता अंजनायं वाक्तुत्वं चाहनुमंत स्मरणा भदेवेत्तम्। बुद्धिबलं यशोधैर्यं निर्भत्मरोगता अञ्जनायं वाक्टुत्वं चाहनुमन्तस्मरणाभदेवेत्तं। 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 बुद्धिबलं यशोधैर्यं निर्भत्मरोगता अञ्जनायं वाक्पटुत्वं चाहनुमन्तस्मरणा भदेवेत्तं। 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 बुद्धिबलं यशोधैर्यं निर्भत्मरोगता अञ्जनायं वाक्तुत्वं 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 चाहनुमन्तस्मरणा भदेवेत्तं। बुद्धिबलं यशोधैर्यं निर्भत्मरोगता अञ्जनायं वाक्टुत्वं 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 चाहनुमन्तस्मरणा भदेवेत्तं। बुद्धिबलं। बुद्धिबलं यशोधैर्यं निर्भत्मरोगता अञ्जनायं वाक्तुत्वं चाहनुमन्तस्मरणा भदेवेत्तं। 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 बुद्धिबलं। बलं यशोधैर्यं निर्भत्मरोगता अञ्जनायं वाक्पटुत्वं चाहनुमन्तस्मरणाभदेवेत्तं। बुद्धिबलं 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 यशोधैर्यं निर्भत्मरोगता।